इस महामंत्र को 2 बार भी सुन लिया तो आपका दुश्मन दुबला हो जाएगा। सूर्यदेव के इस महामंत्र का जाप करने या मंत्र उच्चारण को श्रवण करने के फायदे इस प्रकार है भक्तों। विद्या और बुद्धि का विकास होता है, धन अर्जित करने की नई दिशा मिलती है, कार्यों में सफलता प्राप्त होती है, शत्रुओं से मुक्ति मिलती है और पापी शत्रुओं का सर्वनाश भी होता है। अगर जीवन में शत्रु समेत सभी प्रकार के नकारात्मक शक्तियों से दूर रहना चाहते हैं तो लगातार 21 दिन तक सूर्यदेव के इस महामंत्र का 108 बार जाप या उच्चारण को श्रवण कर सकते हैं। मान्यता है इस मंत्र का प्रभाव बहुत ही तीव्र गति से भक्तों को लाभ देती है। सूर्यदेव का यह प्रभावशाली मंत्र व्यक्ति के जीवन से सभी प्रकार के बाधाओं को नष्ट करके धन ऐश्वर्य से परिपूर्ण करती है। भक्तों, मंत्र उच्चारण सुनते समय सूर्यदेव का ध्यान करते हुए अपने सभी शत्रुओं से मुक्ति पाने और सभी मनोकामनाओं को पूर्ण करने की विनती सूर्यदेव से करते हुए मंत्र संख्या के अनुसार महामंत्र उच्चारण को पूरा अंत तक यानी पूरा 108 बार जरूर सुने। सूर्यदेव आपकी सभी मनोकामनाओं की पूर्ति करना अभी से प्रारंभ कर देंगे। भक्तों, उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च। उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुओ सान्य सप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेशां वीराणां वीराजानी जनस्य च।
उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो
विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो वृषाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च
उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो
विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च
उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो
विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च
उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उदसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सान्यसप्तनः सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो
विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुसान्यसप्तनः सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च उदिसौ सूर्यो अगादुदीदं मामकं वचः यथाहं सप्तनक्षयणो विरसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानि जनस्य च
उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च उद्सौ सूर्यो अगादुदीदं मामकं वचः यथाहं शत्रुवो सप्तनः सप्तनक्षयणो विडसाभिराष्ट्रो विशसहि यथा वेषां वीराणां वीराजानी जनस्य च अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करें। सूर्यदेव आपके सभी संकटों को अवश्य दूर करेंगे भक्तों।